श्रीविष्णुशतरामस्तोत्रच ॐ वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुड्वजं वाराहं पुण्डरीकाक्षं नृसिंहनरकान्तकं हव्यक्तं शाश्वतं विष्णुमनन्तमयमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोत्तरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशङ्कम् मङ्गलं मङ्गलायुधं दामोदरं दामुपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुधैवजं हिरण्यरेतसंदीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघशामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपञ्च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कुटस्थमचलं ज्ञानदं परमं प्रभुं योगिशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुमिति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेनं कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नराः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च चा, गवां गवाङ्लक्षसहस्राणि तिभागी भवे नरः अश्वमेधायुतां पुण्यं फलं प्राप्नोति मानवः